वाल्मीकीय रामायणं बालकाण्डं अथ त्रयस्त्रिंशः सर्गः। तस्य तद्वचनं श्रुत्वा कुशनाभस्य धीमतः शिरोभिश्चरणौ स्पृष्ट्वा कन्या सतमभासत वायुः सर्वात्मको राजन् प्रधर्ष्य यितुमिच्छति अशुभं मार्गमास्थाय नाधर्मं प्रत्यवेक्षते। पितृमत्यः स्म भद्रं ते स्वच्छन्देन वयं स्थितः पितरं नो वृणीष्व त्वं यदि नो दास्यते तव तेन पापानुबन्धेन वचनं न प्रतिच्छता। एवं ब्रुवन्त्य सर्वा स्मः वायुनाभिहताभृशं तासां तु वचनं श्रुत्वा राजा परमधार्मिकः प्रत्युवाच महातेजः कन्या सतमनुत्तमं क्षान्तं क्षमावतां पुत्रः कर्तव्यं सुमहत्कृतम् एकमत्यमुपागम्य कुलं चापेक्षितं मम अलङ्कारो हि नारीणां क्षमा तु पुरुषस्य वा दुष्करं तच्च वैश्चान्तं त्रिदशेषु विशेषतः यादृशी वः क्षमा पुत्रः सर्वासामा विशेषतः क्षमादानं क्षमा सत्यं क्षमा यज्ञाश्च पुत्रिकः क्षमा यशः क्षमा धर्मः क्षमायां विष्ठितं जगत् विसृज्य कन्यः काकुत्स्थ राजा त्रिदशविक्रमः मन्त्रज्ञो मन्त्रयामाश प्रदानं सह मन्त्रिभिः देशे काले च कर्तव्यं सदृशे प्रतिपादनम्। एतस्मिन्नेव काले तु चूली नामा महाद्युतिः उद्भरेतः शुभाचारो ब्राह्मं तपः उपागमत् तपस्यन्तमृषिं तत्र गन्धर्वीं पर्युपासते सोमदानाम भद्रं ते उर्मीलातनया तदा सा च तं प्रणता भूत्वा शुश्रूषणापरायणः उवासकाले धर्मिष्ठा तस्यास्तुष्टो भवद्गुरुः। स च तां कालयोगेन प्रोवाच रघुनन्दन परितुष्टोऽस्मि भद्रं ते किं करोमि तव प्रियं। परितुष्टं मुनिं ज्ञात्वा गन्धर्वीं मधुरस्वरम् उवाच परमप्रीता वाक्यज्ञा वाक्यकोविदं लक्ष्म्या समुदितो ब्रह्म्या ब्रह्मभूतो महातपः ब्राह्मेण तपसा युक्तं पुत्रमिच्छामि धार्मिकम्। अपतिश्चास्मि भद्रं ते भार्या चास्मि न कस्यचित् ब्राह्मेणोपगतायाश्च दातुमर्हसि मे सुतं तस्यः प्रसन्नो ब्रह्मर्षि ददौ ब्राह्ममनुत्तमं ब्रह्मदत्त इति ख्यातं मानसं चूलिनः सुतं। स राजा ब्रह्मदत्तस्तु पुरी मध्ये वसत्तदा काम्पिल्यां परया लक्ष्म्या देवराजो यथादिबं सबुद्धिं कृतवान् राजा कुशनाभः सुधार्मिकः। ब्रह्मदत्याय काकुत्स्थ दातुं कन्या सतं तदा तमाहूय महातेजा ब्रह्मदत्तं महीपतिः ददौ कन्या सतं राजा सुप्रीतेनान्तरात्मना यथाक्रमं तदा पाणिं जग्राह रघुनन्दन। ब्रह्मदत्तो महीपालस्तासां देवपतिर्यथा स्पृष्टमात्रे तदा पाणो विकुब्जा विगतज्वरः युक्तं परमया लक्ष्म्या बभौ कन्या सतं तदा स दृष्ट्वा वायुना मुक्तः कुशनाभो महीपतिः बभूभ परमप्रीतो हर्षं लेभे पुनः पुनः कृतोद्वाहं तु राजानं ब्रह्मदत्तं महीपतिं सदारं प्रेषयामास सोपाध्याय गणं तदा सोमदापि सुतं दृष्ट्वा पुत्रस्य सदृशीं क्रियां यथा न्यायं च गन्धर्वीं स्नुषास्ता प्रत्यनन्दतः स्पृष्ट्वा पृष्ट्वा च तः कन्यः कुशनाभं प्रशस्य च। इत्यर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे त्रयस्त्रिंशः सर्गः।